एकोनपञ्चाशः सर्गः। घोरेण शरबन्धेन बद्धौ दशरथात्मजौ निःश्वसन्तौ यथा नागौ शयानौ हृदि रुक्षितौ। सर्वे ते वानरश्रेष्ठाः ससुग्रीवमहाबलाः परिवार्य महात्मानौ तस्थो शोकपरिप्लुताः। एतस्मिन्नन्तरे रामः प्रत्यबुध्यत वीर्यवान् स्थिरत्वात् सत्त्वयोगाच्च शरैः सन्दानितोऽपि सन्। ततो दृष्ट्वा सरुधिरं निषण्णं गाढमर्पितम् भ्रातरं दीनवदनं पर्यदेव यदातुरः। किं नु मे सीतया कर्कार्यं लब्धया जीवितेन वा शयानं योऽद्य पश्यामि भ्रातरं युधि निर्जितं। शक्या सीता समानारी मर्त्यलोके विचिन्वता। न लक्ष्मणः समो भ्राता सचिव साम्परायिकः। परित्यक्ष्याम्यहं प्राणान् वानराणां तु पश्यतां यदि पञ्चत्वमापन्नः सुमित्रानन्दवर्धनः। किं नु वक्ष्यामि कौसल्यां मातरं किं नु कैकेयीम्। कथमम्बां सुमित्रां च पुत्रदर्शनलालसां विवस्त्सां वेपमानां च वेपन्तीं कुररीमिव। कथमाश्वासयिष्यामि यदि यास्यामि तं विना। कथं वक्ष्यामि शत्रुघ्नं भरतं च यशस्विनं मया सह वनं यातो विना तेनाहमागतः। उपालम्भं न शक्ष्यामि सोढुमम्बा सुमित्रया। इहैव देहं त्यक्ष्यामि न हि जीवितुमुत्सहे। धिङ्मां दुष्कृतकर्माणम् अनार्यं यत्कृते ह्यसौ। लक्ष्मणपतितश्येते शरतल्पे गता सुवत्। त्वं नित्यं सुवेशन्नं माम् आश्वासयसि लक्ष्मण। गतासुर्णाद्य शक्तोऽसि मामार्थमभिभाषितुं येनाद्य बहवो युद्धे निहता रक्षसाक्षितौ। तस्यामेवाद्य शूरस्त्वं शेषे विनिहतः शनैः। शयानशरतल्पेऽस्मिन् सशोणितपरिसृतः शरभूतस्ततो भासि भास्करोस्तमस्तमिव व्रजन्। शरभूतस्ततो भासि भास्करोस्तमिव व्रजन्। बाणाभिहतमर्मत्वान्न शक्नोषीह भाषितुम्। रुजा चाब्रुवतो यस्य दृष्टिरागेन सूच्यते। यतैव मां वनं यान्तम् अनुयातो महद्युतिः। अहमप्यनो यास्यामि तथैवैनं यमक्षयम्। इष्टबन्धुजनो नित्यं मां च नित्यमनुव्रतः। इमामद्य गतोऽवस्था ममानार्यस्य दुर्णयैः। सुरुष्टेनापि वीरेण लक्ष्मणेन न संस्मरे।
परोषं विप्रियं चापि श्रावितं तु कदाचन विससर्जैकवेगेन पञ्चबाणशतानि यः यश्वस्त्रेष्वधिकस्तस्मात् कार्तवीर्याच्च लक्ष्मणः अस्त्रैरस्त्राणि योऽहन्याच्चक्रस्यापि महात्मनः सोऽयमोर्व्यां हतश्चेते महार्हशयनोचितः तत्त्वमित्याप्रलप्तं मां प्रदक्ष्यति न संशयः यन्मया न कृतो राजा राक्षसानां विभीषणः अस्मिन् मुहूर्ते सुग्रीव प्रतियातो मितोऽर्हसि मत्वा हीनं मया राजन् रावणोऽभिभविष्यति अङ्गदं तु पुरस्कृत्य ससैन्यं सपरिच्छदम् सागरं तर सुग्रीव नीलेन च नलेन च कृतं हि सुमहत्कर्म यदन्यैर्दुष्करं रणे वृक्षराजेन तुष्यामि गोलाङ्गोलाधिपेन च अङ्गदेन कृतं कर्म मैन्देन द्विविधेन च युद्धं केसरेणासङ्ख्ये घोरं सम्पातिना कृतं गवयेन गवाक्षेन शरभेन गजेन च अन्यैश्च हरिभिर्युद्धं मदर्ते त्यक्तजीवितैः न चातिक्रमितुं शक्यं दैवं सुग्रीवमानुषैः यत्तु शक्यं वयस्येन सुहृदा वा परं मम कृतं सुग्रीव तत्सर्वं भवता धर्मभीरुणा मित्रकार्यं कृतमिदं भवद्भिर्वाणरर्षभाः अनुज्ञाता मया सर्वे यथेष्टं गन्तुमर्हथ शुश्रुस्तस्य ये सर्वे वानरा परिदेवितं वर्तयां चक्रिरे श्रोणे नेत्रे कृष्णे तरेक्षणाः ततः सर्वाण्यनीकानि स्थापयित्वा विभीषणः आजगाम गदापाणिस्त्वरितं यत्र राघवः तं दृष्ट्वा त्वरितं यान्तं नीलाञ्जनचयोपमं वानरादुद्रुवुः सर्वे मन्यमानास्तु रावणिम् इत्याश्री श्रीमद्रामायणे वाल्मीकि आदिकाव्ये युद्धकाण्डे एकोनपञ्चाशः सर्गः